कर्णे विस्मयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः दष्टवागं दस्तनोभिः विषेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ लं नमस्ते गणपते तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं व्रतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तातु अवपुरस्तातु अवोत्तरात्तातु अवदक्षिणात्तातु अवचोर्ध्वात्तातु अवाधरात्तातु सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदन्त्वत्तो जायते सर्वं जगदन्त्वत्वस्तिष्ठति सर्वं जगदन्त्वयि लयमेष्यति सर्वं जगदन्त्वयि प्रच्येति तं भूमिरापो नलो निलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्थेन्दुलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्च आन्त्यरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सकुंसिदानन्दिः सैषा गणेशविद्या गणकरुषिः नित्युद्गायत्री देवदेवा पाण्डुरङ्गा दीनमन्दारा सेवयुसने काममय्या जीवनाधारा देवदेवा पाण्डुरङ्गा दीनमन्दारा जीवनाधारा माटी माटिकी वेणुमुंदु मौनमेंदुकु गिरिधरा मनसु विप्पि प्रेमतोड़ा माटलाडुमो श्रीधरा नेतिकैना येनातिकैना नेतिकैना येनातिकैना नीलनिवारणा नीलवारणा देवदेवा पाण्डुरङ्गा दीनमन्दारा सेवयुसने कावमय्या जीवनाधारा परुगुलिडुमो देनि कोरको तेरमु मनसुकु తెలియదు प्रतिपदमुन जगमुलन्नी ब्रह्ममयमनि ఎరుగదు భావమంతయు నీవు కానిది భావమంతయు నీవు కానిది బంధమే తొలగదు భయముడనాడదు దేవదేవా పాండురంగా దీనమందారా సేవయుసనే కావుమైన జీవనాధారా శ్యామ సుందర నామ జపమే సకల జీవుల కర్తవ్యము స్వామినిపై ప్రేమ లేనిదేమియున్నా వ్యర్థము శ్యామ సుందర నామ జపమే సకల జీవుల కర్తవ్యము స్వామినిపై ప్రేమ లేనిదేమియున్నా వ్యర్థము శ్రీ మనోహర ఈ విశ్వముపై శ్రీ మనోహర ఈ విశ్వముపై చిలుపుదయా రసము శ్రీరహిత మంగళము